श्रीराहुकवचम्। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैहितेयं करालास्यं लोकानां भयप्रदं नीलाम्बरशिरः पातु ललाटं लोकबन्धितः चक्षुषी पातु मे राहुः श्रोत्रे त्वद्शरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहविकासूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरकरौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विदुन्तुदः कटिं मे विकटः पातु पूरो मे सुरपूजितः स्वर्भानुर्जानुने पातु चन्द्रे मे पातु जाड्यः गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। राहोरिदं कवचमृद्धिदवस्तुदं यो भक्त्या पठत्यनुदिनं नियतः शुचिः सन् प्राप्नोति कीर्तिमतुलां श्रियमृद्धिमायुः आरोग्यमात्मविजयं च हि तत्प्रसादात्। इति श्रीमहाभारते धृतराष्ट्रसञ्जयसंवादे द्रोणपर्वणि राहुकवचं सम्पूर्णम्।